आगिरोः बन्धो तपसा सदोषाः अभिः बन्धो तपसस्तभिः यान्तपासा गिरागिरागिशब्दोहन्ध अमित्रः पुत्रः दस्युः चाविशून्यभारात् कुण्डाः निबन्धो अभिभवत्तो जासयं भद्रामोह अभिमादिशाहः विश्वतस्य मे सहोदिसहाः स्वास्नो जहपतानासुभिः अमाजसन्दमपरेणोऽस्ति जगद्विद्वाः विशस्सविषेदः अम्पाः बन्धो अर्थगज्जहीराहं च तनोप्रावधेयाः जवैः यजन्ते यस्तु पद्मे हरिताङ्गताभिधेन साफले विश्वदायः अन्नो वज्रन्नन्दविभावादुत्सहनामदस्सूरदमोहद्याथे अभित्रेहि दक्षिणतो भाववेदाः वृत्तानि जङ्गनामभूये गृहोमित्येतरणं मध्वो अग्रामवावूपांशप्रातमर्तिदाः प्रियाः बन्धो सरतामार्जन्तो हर्षाबाणासो सुषितामानस्वः दिग्वेशावायुदाहंसितानः अभिप्रियन्तु नरोः अग्निः रूपोपाः अग्ने दीपबन्धो दृष्टः हस्तवेदानिर्दशाहुरे होर्णगिरिगेते अत्वागिसत्वं निवाजस्त्वमेरवोष निवाहारो विभृतोः वस्वः सः सदस्वमन्योविवादिवस्वे रजन्धणं तामुणन् पेशस्तोहन्ध उग्रन्तेः पादो गन्धारो रद्धे वशीवशन्नयसे गजत्वं जेकोः बहो नामाभिवन्नवीडितो विषं जलके संशीषादीयकृत्तरक्तयाः विषामयं जुमन्तं कोशं विजयाय कण्वहे विशेषकरेन्द्राजुमानप्रभोः अस्माकं बन्धो अधिपावावेह यन्ते नाम साहुरे प्रणेमसे विज्ञातमुत्संविदा बभूत अभूत्यासाजवज्रसायकः सहोह विवर्षविभूतवत्तारं तत्साहानो सहमेः धेरि महानरस्सुपुरुभूत संसुधे संसृष्टं धरामभयं समाधूतमस्मभ्यं दत्तावरुणस्य वन्युः यन्दताः नवजायेषु तत्रावः पराजितासो अपनिराजन्त सहस्रशीर्षन्धेवं विश्वाक्षं विश्वशम्भुवं विश्वन्दारागणं देवमक्षरं परमं पदं विश्वतत्परभां नित्यं विश्वं दारागणं हरि विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पदिं विश्वस्यात्मेश्वरकं शाश्वतकं शिवमच्युतं नारागणं महाज्ञेयं विश्वात्मानं परागणं नारागणपरो ज्योतिरात्मारागणपरः नारागणपरब्रह्मा तत्त्वं नारागणपरः नारागणपरो ध्यानं नारागणपरः यच्चकञ्चिज्जगत् सर्वं दृश्यते सूयते विव अन्तर्बहिश्च तत्सर्वं नारागणस्थितः अनन्तमव्ययं कविकं समुद्रे तं विश्वशम्भुवं पद्मकोशाप्रतीकाशन्दया चाप्यद्भोगः अतो निश्चावितस्याप्तेनाभ्यामुपरि तिष्ठति द्वारमानापुरं भाति विश्वस्यागतनं महत् सन्ततकं शिलाविस्तुलं भर्त्याकोशसन्धिवं तस्यां ते सुचरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मद्देवः लग्ने विश्वार्थिर्विश्वलोकः सोग्रवग्निवजं तिष्ठन् दाहानवजरकलिः ईदकोत्कमदशागरस्वागस्सन्ततः अन्ताविदस्वं देहपादादनमस्तकः तस्य मद्देवं निशिकाणिकोऽध्वनुपस्थितः ईदकोगितमद्वस्त्वादुत्कुल्लेके भवास्मः ईवानशोकवत्सन्नपीतः स्मर्पणोपभ तस्यार्थिकाय मध्ये परमात्मानिवस्थितः सब्रह्म स शिवः स हरिशन्धः सोऽक्षरपरमस्वराट् ॐ तद्ब्रह्म ॐ तद्वासु ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वं भोवित्परो नमः अन्तःसरतिभूतेषु बहाजं विश्वमूर्तिषु त्वं विघ्नस्समुचत्कारस्तं विष्णस्त्वं दुर्गस्त्वं विन्ध्यस्त्वं अग्निस्त्वं आदिस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं प्रजापतिः योपानां पुष्पं वेद पुष्पवान् प्रजावान् पुष्पवान् भवति चन्द्रमाः अपापुष्पं पुष्पवान् प्रजावाः पुष्पवान् भवति एवं वेद योपामायतनं वेद आयतनं भवति अग्निर्वा अपामायतनं भवति योऽग्निरायतनं वेद आयतनं भवति आयतनं भवति लोपामायतनं वेद आयतनं भवति आयतनं वेद लोपामायतनं वेद आयतनं भवति असोभैतपन्थमायतनं आयतनं वेद वाचोवैयामश्रुतपद आयतनं वेद लोपामायतनं वेद आयतनं भवति चन्द्रमाः अपामागतनं आगतनं वेद चन्द्रमस आगतनं
एवं वेद योपामागतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामागतनं नक्षत्राणामागतनं वेद आदौ वै नक्षत्राणामागतनं एवं वेद योपामागतनं वेद आयतनवान् भवति पर्जन्योऽपा अपामागतनं यत्पर्जन्यस्यागतनं वेद पर्जन्यस्यागतनं योपामागतनं वेद आयतनं भवति संवत्सरो वा अपामागतनं संवत्सरस्यागतनं वेद आदौ वै संवत्सरस्यागतनं एवं वेद योत्सनामं प्रतिष्ठितं वेद प्रत्ययवतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि महादेवे च विद्महे विष्णुपत्नी च धीमहि एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तत्पुरुषाय विद्महे महादेवाय धीमहि गणाधिकाय विद्महे कर्मसिद्धये च धीमहि तत्पुरुषाय विद्महे महासेनाय धीमहि तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि दाशरथाय विद्महे जानकीवल्लभाय धीमहि आञ्जनेयाय विद्महे महाबलाय धीमहि वज्रनकाय विद्महे तिष्ठतमस्ताय धीमहि वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि वैश्वानराय विद्महे रानीराय धीमहि भास्कराय विद्महे महाज्योतिकराय धीमहि हंसाय विद्महे परमहंसाय धीमहि पाञ्चजन्याय विद्महे वामवानाय धीमहि सरस्वत्यै च विद्महे विद्यारूपिण्यै च धीमहि अन्नपूर्णाय विद्महे सर्वसञ्जीवन्यै धीमहि आद्यागनाय विद्महे कन्याकुमार धीमहि भुजङ्गेशाय विद्महे सर्पराजाय धीमहि गोधनाथाय विद्महे भवपुत्राय धीमहि हरिहरपुत्राय विद्महे शबरिमलेवासाय धीमहि तन्नो अय्यप्पः स्वामिः प्रचोदयात् राजाधिराजाय विजयगताय नमो वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओ वेदां ब्रह्मणो वेदामृतेन मृतां पुरिः तस्मै ब्रह्म च ब्रह्मा च आयुष्कीर्तिं मृतां ददुः हरिहरपुत्रय्यप्पस्वामिगतां नमः सायङ्कालसन्ध्यापूजां दर्शनस्वस्तिः वेदोक्तसारः मन्त्रपुष्पं समर्पयामि लोकवीरं महापुरुषं सर्वरक्षाकरं दिवं पार्वतीहृदयानन्दनं शास्त्रां प्रणमाम्यहं स्वामिये विप्रपूज्यं विश्ववन्द्यं विश्वशम्भो प्रियं सुतं चित्रप्रसादरतं शास्त्रां प्रणमाम्यहं भक्तवाहनगमनं कारुण्यामृतसागरं सर्वविघ्नहरं देवं शास्त्रां प्रणमाम्यहं अस्मद्गुणेश्वरं देवम् अस्मत्शत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्त्रां प्रणमाम्यहं यम्बकमुरारीशं गणाधिपसमन्वितं गजारूढमहं वन्दे शास्त्रां प्रणमाम्यहं शिवविद्यासमोद्भूतं श्रीनिवासतनुभवं शिखिवाहननुजं वन्दे शास्त्रां प्रणमाम्यहं माता पिता देवो महेश्वरः त्वं शास्त्रां वहं वन्दे महावैतरयानिधे सर्वभूतहृदयात्मनः दशरक्षा महाबाहो शास्त्रां तुभ्यं नमो नमः विशारदं विचित्रवयोवसनवर्णोद्भवतावहस्तं उत्तुङ्गरत्नमुपदन्तमुदाग्रकेशं शास्त्रां विष्टवरदं शरणं प्रपद्ये देवं मास्तुजानविनाशनं भक्ताभीष्टप्रदातारं शास्त्रां प्रणमाम्यहं केरळे केलिविग्रहम् आन्तर्प्राणपरं देवं शास्त्रां प्रणमाम्यहं सत्सरक्षमेधार्थं नित्यशुद्धः पठे नरः तत्सत्प्रसन्नो भगवान् शास्त्रां पशुपालभिषेकं बललियति पशुप्रियभिषेकं शबरियति पशुपालभिषेकं बललियति पशुप्रियभिषेकं शबरियति पार्वती तनया पार्वती तनया मुरुगनया हरिहरतनया अभिषेकं बललियति अभिषेकं बललियति अभिषेकं बललियति अभिषेकं बललियति
శబరియరి పశుపాలభిషేకం పళనియరి పశునయ్యభిషేకం శబరియరి ఆవడి ప్రియరే మురుగనయ్య తిరుముడి ప్రియనే అయ్యనయ్య కావడి ప్రియనే మురుగనయ్య తిరుముడి ప్రియనే అయ్యనయ్య పశుపాలభిషేకం పళనియరి పశునయ్యభిషేకం శబరియరి పశుపాలభిషేకం పళనియరి పశునయ్యభిషేకం శబరియరి శంభునది స్థాన పళనియరి పంపనది స్థాన శబరియరి శంభునది స్థాన పళనియరి పంపనది స్థాన శబరియరి పశుపాలభిషేకం పళనియరి పశునయ్యభిషేకం శబరియరి పశుపాలభిషేకం పళనియరి పశునయ్యభిషేకం శబరియరి కార్తీక దీపం మురుగనయ్య మకరజ్యోతి ప్రియనే అయ్యనయ్య కార్తీక దీపం మురుగనయ్య మకరజ్యోతి ప్రియనే అయ్యనయ్య పశుపాలభిషేకం పళనియరి పశునయ్యభిషేకం శబరియరి పశుపాలభిషేకం పళనియరి పశునయ్యభిషేకం శబరియరి నరోహర మురుగనయ్య శరణం శరణం అయ్యనయ్య నరోహర మురుగనయ్య శరణం శరణం అయ్యనయ్య పశుపాలభిషేకం పళనియరి పశునయ్యభిషేకం శబరియరి పశుపాలభిషేకం పళనియరి పశునయ్యభిషేకం రామ నమో రామ నమో రామ నమో సీతారామ నమో రామ నమో రామ నమో రామ నమో సీతారామ నమో హరయో శ్రీరామ నమో యమునా తీర కృష్ణ నమో సరయూ తీర రామ నమో యమునా తీర కృష్ణ నమో రామ నమో రామ నమో రామ నమో సీతారామ నమో రామ నమో రామ నమో రామ నమో సీతారామ నమో అయోధ్యవాసి రామ నమో గోకులవాసి కృష్ణ నమో అయోధ్యవాసి రామ నమో గోకులవాసి కృష్ణ నమో రామ నమో రామ నమో రామ నమో సీతారామ నమో రామ నమో రామ నమో రామ నమో సీతారామ నమో దశరథ నందన రామ నమో వసుదేవ నందన కృష్ణ నమో దశరథ నందన రామ నమో వసుదేవ నందన కృష్ణ నమో రామ నమో రామ నమో రామ నమో సీతారామ నమో రామ నమో రామ నమో రామ నమో సీతారామ నమో కౌసల్యతనయ రామ నమో దేవకి తనయ కృష్ణ నమో కౌసల్యతనయ రామ నమో దేవకి తనయ కృష్ణ నమో రామ నమో రామ నమో రామ నమో సీతారామ నమో రామ నమో రామ నమో రామ నమో సీతారామ నమో సీతారామ రామ నమో రాధారమణ కృష్ణ నమో సీతారామ రామ నమో రాధా
रक्षक राम नमो पाण्डव रक्षक कृष्ण नमो सुग्रीव रक्षक राम नमो पाण्डव रक्षक कृष्ण नमो राम नमो राम नमो राम नमो सीता राम नमो राम नमो राम नमो राम नमो सीता राम नमो रावण राम नमो कंस नमो